सीता कृष्ण कृष्ण हरे हरे हरि जो हरे राम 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 समर्पया गोत्रस्या कौशिक गोत्रोत्पन्न कालिदास शांतिरसगोत्रोत्पन्न जीवी जी शास्त्रीनायुष्यावृत्तिवत्सगोत्रोत्पन्न आदिराजो फणिराज रामरेयस्य प्रसाद कारुषः कुटुम्बानां रोत्पन्नस्य वेंकट राव शर्मणः रामधेयस्य भारद्वाजगोत्रोत्पन्न साई महेश इंद्राराज नामधेयस्यायुष्यावृत्त्यर्थ आश्रमगोत्रोत्पन्नस्य वेंकट राम शास्त्री शर्मणः नामधेयस्य वेंकट राजलक्ष्मी नाम्याः वल्लेश्वरी नाम्याः सर्वकुम्भानाम् आयुष्यावृत्त्यर्थं श्री सर्वकुम्भानाम् सर्वेषां महाजनानां सर्वकुम्भानाम् क्षेमस्थैर्य वैकुंठे महोत्सव महापर्वणि सहस्रनामपूजनेन सर्वान् सर्वात्मना सर्वंसि स्तोत्रं नाम पूजने भगवान् सर्वात्मना सर्वं प्रियं सीतानाम परब्रह्मणे सर्वेषां महाजनानां भक्तवृन्दानां भक्तमजानां सप्तगोत्राणां तत्तदा सर्वे चतुर्वर्णानां सर्वेषां महाजनानां सुप्रीता सुप्रसन्ना सर्वमंगलमांगड्ये शरण्ये त्र्यम्बके गौरी नारायणमोस्ते नारायणायुक्तः वासुदेवः तस्य प्रकटलीलस्त यः परस्त महेश्वरः सुवर्ण सुवर्ण दिव्या మీకు వెనక మా వీడియోస్ నచ్చినట్టయితే లైక్ చేయండి, కమెంట్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.